गुरुभ्यो नमः हरि ओम। नारायण उपनिषद ओम सहनावतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। नारायण उपनिषद ओम अथ पुरुषो हवै नारायणो कामयत प्रजा शिजेति। ओम अथ पुरुषो हवै नारायणो कामयत प्रजा शिजेति। नारायणात् प्राणो जायते नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च मनः सर्वेन्द्रियाणि च खं वायुज्योतिराप पृथिवी विश्वश्वधारिणी खं वायुज्योतिराप पृथिवी विश्वश्वधारिणी नारायणात् ब्रह्मा जायते नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायणात् इन्द्रो जायते नारायणात् प्रजापतय प्रजायन्ते नारायणात् प्रजापतय प्रजायन्ते नारायणात् द्वादश आदित्या रुद्रावशवः सर्वाणि च छन्दागंसे नारायणात् द्वादश आदित्या रुद्रावशवः सर्वाणि च छन्दागंसे नारायणातेव समुत्पद्यन्ते नारायणातेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते नारायणे प्रलीयन्ते। एक्शन ओम अथ पुरुषो हवै नारायणो कामयत प्रजा शिजेति। नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुज्योतिराप पृथिवी विश्वश्वधारिणे। नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायणात् प्रजापतय प्रजायन्ते नारायणाद्वादशो आदित्या रुद्रा
बसवः सर्वाणि च छन्दांसि नारायणाते वशमुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवाश्च नारायणः छत्रश्व नारायणः द्यावा पृथिव्यो च नारायणः कालस्य नारायणः दिशाश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदकं सर्वम् नारायण एवेदकं सर्वम् यत् भूतं यच्च भव्यम् यत् भूतं यच्च भव्यम् निष्कलो निरञ्जनो निर्विकल्पो निराख्यातो शुद्धदेव एको नारायणः निष्कलो निरञ्जनो निर्विकल्पो निराख्यातो शुद्धदेव एको नारायणः नाद्वितीयोऽस्ति कश्चित् नाद्वितीयोऽस्ति कश्चित् य एवं वेद य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति ॐ इत्यग्रे व्याहरेत् ॐ इत्यग्रे व्याहरेत् नम इति पश्चात् नम इति पश्चात् नारायणाय इत्युपरिष्टात् नारायणाय इति परिष्टात् ॐमित्येकाक्षरम् ॐमित्येकाक्षरम् नम इति द्वे अक्षरे नम इति द्वे अक्षरे नारायणाय इति पञ्चाक्षराणि नारायणाय इति पञ्चाक्षराणि एतत् वै नारायणसाष्टाक्षरं पदम् एतत् वै नारायणसाष्टाक्षरं पदम् यो ह वै नारायणसाष्टाक्षरं पदमध्येति यो ह वै नारायणसाष्टाक्षरं पदमध्येति अनपब्रुवस्वर्बमायुरेति अनपब्रुवस्वर्बमायुरेति विन्दते प्राजापत्यगं रायस्पाशगोपत्यम् विन्दते प्राजापत्यगं रायस्पाशं गोपत्यम् ततमृतत्तमश्नुते ततमृतत्तमश्नुत इति ततमृतत्तमश्नुते ततमृतत्तमश्नुत इति य एवं वेद ॐ शान्ति शान्ति शान्ति
श्रीमद् भगवत गीता चैप्टर 13 वसुदेव सुतम देवम कंसचाणोरमर्दनम देवकी परमानंदम कृष्णं वंदे जगत गुरुं अथ त्रयोदश अध्याय क्षेत्रक्षेत्रज्ञ विभाग योग श्री भगवान उवाच इदं शरीरं कौन्तेय क्षेत्रमेत्य विधीयते एतत् यो वेत्ति तं प्राहु क्षेत्रज्ञ इति तत्त्वविदः क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रार्गयोर्ज्ञानम् यत्तत्स्ज्ञानमतं मम यत्क्षेत्रं यच्च यादृक्च यत् विकारे यतश्च यत् स च यो यत् प्रभावश्च तत्समासिन मे शृणु ऋषिभिर्बहुधा गीतं छन्दभिर्विविधे पृथक् ब्रह्मा शूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितै महाभूतान्यहंकार बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः इच्छाद्वेषसुखं दुःखं सङ्घातश्चेतनाधृतिः एतत्क्षेत्रं समासेन समीकारमुदारितम् अमानित्थम् अदम्यत्वम् अहिंसाकान्तिरार्जवम् आचार्योपासनम् शौचम् स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहंकार एव च जन्मा मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् अशक्तिरनवेशंग पुत्रधारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तेरभ्यभिचारिणि विवेक्तादेशशेरित्यम् अरतीर्जनसंशदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतच्ज्ञानमिति प्रोक्तम् अज्ञानं जदतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि जज्ञत्वामृतमश्नुते अनादिमत्परं ब्रह्म नाशत्तन्नाशदोच्यते सर्वतः पाणिपादं तत् सर्वतोक्षी शिरोमुखम् सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् अशक्तं सर्ववृच्चैव निर्गुणं गुणभक्त्रिच बहिरन्तस्य भूतानां अचरम चरमेव च
सूक्ष्मत्वात्तदविज्ञेयम् दुरस्थम् चान्तिके च तत् अविभक्तम् च भूतेषु विभक्तमिव च स्थितम् भूतभक्त्रि च तच्छ्गेयम् ग्रशिष्णु प्रभवेष्णु च ज्योतिषामपि तज्ज्योति तमसा परमोच्यते ज्ञानंगेयं ज्ञानगम्यं हृदि सर्वस्य विस्थितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चुक्तं समाशतः मद्भक्ता एतद्विज्ञाय मद्भावायुपपाद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारंस्य गुणांश्चैव वित्ते प्रकृतिसंभवान् कार्याकरणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरोषा सुखदुःखानां भक्तृत्वे हेतुरुच्यते पुरुषा प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदशतयोनिजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वित्ति पुरुषं प्रकृतिं च गुणेशः सर्वथा वर्तमानोऽपि स च भूयधिजायते ध्येनेनात्मनि पश्यन्ति केचिदात्मनमात्मना अन्येषां केन योगेन कर्मयोगेन चापरे अन्येते भवनाजन्त श्रुत्वान्येभ्य उपाशते तेऽपि चातीतरन्तेव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्तं स्थावरजङ्गमम् क्षेत्राक्षेत्रागसंयोगात् तद्विद्धि भरतर्षव समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम् विनश्यत् स विनश्यन्तं या पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमेश्वरम् नाहि नास्त्यात्मनात्मानं ततो याति परां गतिम् प्रकृत्यैवा च कर्माणि क्रियमाणानि सर्वशः यपाश्यति तथात्मानम् अकर्तारं सपाश्यति यदा भूता पृथक् भाव एकस्थम् अनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणत्वात् परमात्मयमाद्वयः शरीरस्तपि कौन्तेय नाकारोति न लेप्यते यथा सर्वगतं सूक्ष्म आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येक कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्राक्षेत्रार्गयोरेव अन्तरं ज्ञानचक्षुषा भूता प्रकृतिमोक्षं च ये विदुर्जन्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु
ब्रह्म विद्यायाम योग शास्त्रे श्री कृष्णार्जुन संवादे क्षेत्र क्षेत्रज्ञ विभाग योग नाम त्रयोदश अध्यायः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। श्री रामकृष्ण मंगल शासनम, श्री रामकृष्ण मंगल शासनम। मंगलम देशिकेन्द्राय यमिनांग चक्रवर्तिने पराशक्ति स्वरूपिण्यै देव्यै मात्रे च मंगलम्। सत्यसंधस्य भक्तस्य स्कुदीनामस्य शूनवे गदाधराय मेरिन्याम् अवतीर्णाय मंगलम्। गदाधर सुनामने च भक्त्याविष्टित चेतसे अनाद्रितान वेद्याय मंगलम् ब्रह्मचारिणे। अवतारण दक्षाय सन्निधो दक्षिणेश्वरे अपूर्वकालिका पूजा निरतायस्तु मंगलम्। मथुरानाथ विश्वास सेवानिवृत चेतसे तपश्चरणशीलाय योगीशायस्तु मंगलम्। साधकव्याज संदिष्ट सर्वात्माय शुभार्थमने सर्वतंत्र स्वतंत्राय नित्य सिद्धाय मंगलम्। तपसी ब्रह्मचर्ये च यासस्य स्वधर्मिणे तस्याश्री शारदा देव्या भर्ते भवतु मंगलम्। तोतापुरी यदि प्राप्त चरमाश्रम हेतुके समाधो निर्विकल्पाख्ये सुदीर्घस्ताय मंगलम्। स्थिताय मातुरादेशा जगत उद्धार कारणात् पूर्णाहंता स्थितो भाव मुखे भवतु मंगलम्। पश्यते मातरम् स्त्रीषु मृत्पिंडम् कंचनम् तथा सर्वभूतेषु च ब्रह्म मायातीताय मंगलम्। सदारपि विरक्तानां यतीनां पुरतस्तु य सदाशिवस्वरूपाय तस्मै भवतु मंगलम्। ब्रह्मानन्दादिदशिष्य गणपूज्य पदायते तेषु दीप्तात्मबोधाय परमहंसाय मंगलम्। गर्ज वेदांत सिंहेन विवेकानन्दरूपिणा अभास्तनित्रभूरेण कारे तस्मै च मंगलम्। संसार सागरत्तार शेतुभूताङ्घ्रिणेन वे गुरवे सर्वलोकानां रामकृष्णाय मंगलम्। ओम स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतार वरिष्ठाय रामकृष्णाय मंगलम्। मंगलम् गुरुदेवाय देव्यै मात्रे च मंगलम्। मंगलम् भक्तवृन्देव्य सर्वलोकाय मंगलम्। मंगलम् गुरुदेवाय देव्यै मात्रे च मंगलम्। मंगलम् भक्तवृन्देव्य सर्वलोकाय मंगलम्। ॐ स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतार वरिष्ठाय रामकृष्णाय ते नमः।
जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोषित्वा प्रणमामि मुहुर्मुहुः। नमः श्रीयतिराजाय विवेकानन्दशूरये सच्चित्सुखस्वरूपाय स्वामिने तापहरिणे। ॐ शान्ति शान्ति शान्ति। हरि ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु। जय श्री गुरु महाराज जी की जय। जय महामाई की जय। जय स्वामी जी महाराज जी की जय। जय गंगा माई की जय। प्रभाती आजकेर मतो एखाने शेष हलो। प्रभाती शोना जाए प्रतिदिन भारतीय समय सकाल 6:15 থেকে। সবাইকে আন্তরিক শুভেচ্ছা ও সকলের মঙ্গল প্রার্থনা করে আজকের মতো প্রভাতী থেকে বিদায় নিচ্ছি।